परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच स्वस्वाधर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः सानन्दनवं पुनरेवाभ्यवासता। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायण स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवासुराम्। को धर्मः सर्वधर्माणां भवतः परमो मतः विन्द्यवन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यं स यजमानस्तमेव च। अनादिर्धनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणः पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेवैवक्षये अस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं शृणुवाकभयापः। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिवे परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्भगत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतविद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यया पुरुषा साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्येत प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थानरभूतातिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः सर्वेश्वरः स्वयंभो शम्भुरादित्य पुष्कराक्षो महात्मनः अनादिर्नो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मलप्रभुः विश्वकर्मा मनुष्टष्टा स्थविष्ठस्तविदो ध्रुवः आग्रायास्तास्तुता कृष्णो लोहिताक्षाकदर्शनः प्रभो तस्मिकपुत्रामा पवित्रं मङ्गलं परम् तेषां प्राणदा प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अहः सम्मत्तरो वदति प्रभुजया सर्वभूतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरक्षितः वृषाकपिरमेयात्मा सर्वयोगविनिश्चितः सर्वसुमना सत्या समात्मा संहितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिलावप्रुणदुष्टयोनिः शुचिस्रवः अमितः सत्सुतस्थानुपरारोहो महातमाः सर्वविद्वानुर्विश्वक्सेनो सनातनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः शरणं स्वश्रुतर्भुजः राजश्नोर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनवो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो ब्राह्मणः प्राणसूरमोघः सुजिलोषितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः महेन्द्रो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महा
महासक्षर महाकृषिः अनिर्देशर्वपुष्पेमान् नमयात्मा महागुहे महेश्वासो महीभर्ता श्रीनिवासमुदाङ्गतिः अनिरुद्धो सुदर्शो गोविन्दो गोविदाम्बतिः मरीचेतमनोहंसा सुवर्णो भुजगोत्तमः प्रजापतिः अमृत्यो सर्वदिक्षिन्वा सन्धाता सन्धिमास्तिरः अजोदरमनसनहस्रास्ता विश्रुतात्मा सुरारिः गुरुडगुरुतबोधामा सत्या सत्यपराक्रमः निमिषो निमिषास्रग्वे वाचस्पतिरुदारधे अग्रनीरामणे श्रीमान् न्यायो मेहता समीरणः सहस्रमूढा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृत्तात्मा हृदयोदरतिक्रमः अभासंवर्तको वह्निरनिरोधरणीफलः स्वप्रसादः प्रसन्नात्मा विश्वभृग्विश्वभुग्विभो सत्कर्ता सत्कृता साधुर्जन्मर्णहरायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुतिः सिद्धार्था सिद्धिसङ्कल्पः सिद्धिदा सिद्धिसाधनः वृषा एव सभो विष्णुर्वृषपरमा विश्वधरः वर्धनो वर्धमानश्च विविक्तासुतिसागरः सूर्यो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरोधो बृहद्रूपः स्थितिविष्टप्रकाशनः ओजस्तेजो दिविधरः प्रकाशात्मा प्रतापनः दत्तस्पष्टाक्षरो मन्त्रः चन्द्राक्षरभास्करकृतिः अमृतांशोद्भवो भानुः सुतविन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्दजे इष्टो विशिष्ट विशिष्टेश्वर शिखण्डेन उषोऽवृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुरमहीधरः अच्युतः कृतः प्राणः प्राणतो वासवानुदः अपानिदिष्टानामप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो तुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो नारिदेवो पुरन्दरः अशोकस्तारणस्तारः शौरः सौरिणजनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभे महातेरित्रो वृद्धात्मा महाक्षो गरुडद्वयः अतुलः सरभो भीमो समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवानसमितिञ्जयः वृक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगमानमितासनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं करता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानो ध्रुवः परजीवनमस्पुष्ट पुष्ट पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेशे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तारो प्रमाणं वेदमव्यय अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्ठो भूर्धर्मयोगो महामहः नक्षत्रणेमि नक्षत्रे क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्त्वं सुताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुप्रदा सुभा सूक्ष्म सुभो सुप्रदा सुहृत् मनोहरो चक्रोधो वीरबाहुरविदारणः स्वापनः स्वंसो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृत्कर्मे सुदक्षरमक्षरः अविख्याता सहस्राक्षरविधाता कृतलक्षणः भवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृत्कुरुः उत्तलोकोपतिर्गोप्ता ज्ञानगम्यः पुरातनः
लोकदे गोह्यो कवीरो गहनो गुप्तस्य प्रगदाधरः वेदात्मङ्गोत्तः कृष्णो दृढसङ्करसनोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महात्मनाः भगवान् भगहानन्दे वनमाले हलायुधः आदित्यो ज्योतिरादित्या सहस्रगतिसप्तमः सुगन्धा खण्डपरसोर्धारुणो द्रविणप्लुः सर्वदिव्यासो वाचस्पतिरयोनिजः तुषामासामकः सामा निरमानं मे सुजामृषत् सन्न्यासकच्छमासान्तो निष्ठासान्तिपरायण सुवाङ्गसान्तिरस्नष्टा कुमुदा कुवलेशयः गोहितो गोपतनगोप्तावृतवाक्षोषप्रियः अनिवर्त्ये निवृत्तात्मा संक्षेप्ताक्षेपकृच्छवः श्रीवत्सवक्षा श्रीवासः श्रीमतिः श्रीमदाम्बरः श्रीरः श्रीधः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विधिनात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदरेण सर्वतः चक्षुरणि सहस्रस्थिरः भूषयो भूषणो भोगिर्विशोकाशोकनाशनः आचिस्मानर्चितो कुम्भ विशुद्धात्मा विशोधनः अनिरुद्धोषधिरथा प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश्वर केशवः केशिः हरिः कामदेवः कामपालः कामे कान्ताकृतागमः अनिर्दिष्टपुरविष्णुरवीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकरमा महातेजा महोदगः महाकदुर्महायत्वा महायज्ञो महाहविः स्तव्यः स्तोप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूजयिता पुण्यः पुण्यकीर्तिर्णामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सत्कृते सत्कृते सत्ता सत्कोते सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामिनः भूतावासो वासुदेवः सर्वासुनिलयो निलः दर्पः दर्पदो दृप्तो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिस्सदाननः एको नैकास्तवाकाकिं यत्तत्पदमनुत्तमः लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरागश्चन्दनाङ्गरे वीरः विषमशून्यो घृतासीनशिरः महानीमान् लोमाने लोकस्वामी त्रिलोकधे सुमेधामेधजोधन्यः सत्यमेधाधराधरः तेजो विषयदुर्भरः सर्वशस्त्रकृताङ्गदः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाकृतः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविवेकवान् समावर्तो निवृत्तात्मा दुर्धयो दुरितक्रमः दुर्णभो दुर्गमो दुर्गो दुरावासो दुरानिः सुभागो लोकसारङ्गः दुष्टन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः चतुरात्मा चतुर्भावः चतुर्वेदविवेकवान् समावर्तो निवृत्तात्मा दुर्धयो दुरितक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरानिः सुभागो लोकसारङ्गः दुष्टन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दररत्ननाभो सुलोचनः अर्को वाससहस्रङ्गे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधे कुमुदः कुन्दरः कुन्दः परिरम्यः पावनो निलः अमृतार्थो लोको सर्वज्ञो सर्वतोमुखः सुलभः सुप्रतः सिद्धः शत्रुजिच्छत्रुतापनः नैक्रोधो दुर्मलो स्वस्तश्चानो रात्रशोधनः सहस्रासे विश्वाख्यः सप्तजिह्वा सप्तेधा सप्तवाहनः अमोदीर्णगोचिन्तो भयकृद्भयनाशनः अणुभृद्भृदस्फोटो गुणभृद्भृडगुणो महान् अधिकास्त्रस्यास्य प्राज्ञं सोमं समर्थनः भारवृत्कथितो योगी योगी सर्वकामदः आश्रमाश्रमणक्षाम सुवर्णो वायुवाहनः धनुर्धरोधन हृदयदो रणदोषमयितागमः अपराजिता सर्वसः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय व्याधोः प्रियगत्प्रीतिवर्धनः ध्यायसगतिर्ज्योति सुदोषोरतविग्विभुः अभिर्विलोचनः सूर्य सवितारविलोचनः अनन्तो तपभोक्ता सुगतोऽनैकतोऽग्रजः अनिर्विण्णः सामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलप्रियः स्वस्तिदा स्वस्ति स्वस्ति लक्षणः रौद्राकुण्डले चक्रे विक्रम विभूषासनः शब्दादिगा सप्तधा श्रीका सर्वरीकरः
अक्रोरापेशलो दक्षो दक्षिणाक्षमिणाम्बरः विद्वत्तमो वेदमया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्या पुण्यो दुष्कृत्वनाशनः मेधालक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्तश्रीतमन्युर्भयापः तुलश्लोकवेदात्मा मधुसोऽव्यात्सोऽधः अनादिर्भूर्भुवो लक्ष्मी सुविदोचिराङ्गलः जनरोदन जन्मादे भीमो भीमपराक्रमः आधारणलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगासत्पदाचार प्राणधारणवाप्रणः प्रमाणं प्राणविनया प्राणवत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा धर्ममृत्युजरातिगः पूर्वस्वस्तरुस्तार सविता प्रवदामः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्धिकृत्यज्ञे यज्ञभोग्यज्ञसाधनः यज्ञानुकृत यज्ञकुर्या मन्नमन्नादनेव च आत्मयोने स्वयं जातो वैखानः सामगायिनः देवकीनन्दनासनिष्ठाचिति पापनाशनः सङ्गवृन्दनकेशक्रे सारङ्गधन्वागदाधरः दशाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः